भूर्भुवस्व अतो प्रायश्चित होम। ओम तन्नो अग्ने वरुणस्य विद्वान् देवस्य हेडोपयासिष्टां जजिष्टुपन्नीतमासो सुदानो विश्वदेवागुंसि प्रमुदस्व स्वाहा। इदम् अग्निवरुणाभ्यां स्वागुतो। ओम शत्रुनग्ने भमो भवो दीनदिष्टा हस्यावसोसपुष्टो अरखनं वरुणं रराणो ब्रीहिमुडिकं श्रवाणीति स्वाहा। इदम् अग्निवरुणाभ्याम् ओम यासाग्ने सनिभिसत्यभातो सत्यमित्तमया हसीम् अयानुजज्ञभाष्यानु देहि भेषजगो स्वाहा। इदमग्ने ओम चेतसदं वरुणजे सहस्रजज्ञापाशवीततामहन्द देविन्नद्याशविता तदिश्व विश्वमुञ्चतमर्दसर्गा स्वाहा। इदं वरुणाय ओम उदुत्तमं वरुणपाशमश्माधमाधमं देवतमागों हृदायोधावचोदितवत्तवाङ्गुशोधितश्यामं स्वाहा। इदं वरुणाय ओम प्रजापतये स्वाहा। इदं प्रजापतये ओम गणनं त्वः गणपतिं हवामहे प्रियाणं त्वां प्रियपति गङ्गवामहे निधिनां त्वां निधिपति गङ्गवामहे वशममाहमजानि कर्वत्वा महात्मजासिक्रं गुरुवशमं स्वाहा। इदं गणपतये ओम गणपतये स्वाहा। इदं गणपतये ओम गणपतये स्वाहा। इदं गणपतये नमः। अतः ओम नारायण होम ओम विष्णु परमं पदं सदा पश्यन्ति सूर्याः जीवचक्षुरातदारहं ओम गोविन्दाय स्वाहा। इदं गोविन्दाय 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 ओम गोविन्दस्य परिवाराय स्वाहा। इदं गोविन्दाय नमः। यस्यार्थे क्रियते होमं तस्य शान्ति प्रयत्नमे अग्निः सन्तुष्टं वरदोर्भवं गोविन्दाय सन्तुष्टं वरदोर्भवः। तत्र नवग्रह होम प्रथमतः रवि महाग्रह होम। ओम आक्रोशेन रजसा वर्तमानो निवशयं नं मर्तमर्तचं हिरण्येन सवितारथेन देवो जाति भुवनानि पश्यन् स्वाहा। इदं रवि महाग्रहाय ओम रवि महाग्रहाय स्वाहा।